अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहंचिन्तये। ऐतरेयोपनिषदि तृतीये चतुर्थे खंडे पंचमो मंत्र। तदुक्तम् ऋषिणा एतद्विषये वामदेवाख्यस्य ऋषेः सम्मति पुरुषस्य जन्म प्रथमं द्वितीयं तृतीयं इत्येवं रूपेण यद्भवति यद् उपपादितं तद्विषये अस्य महर्षेः सम्मतिं दर्शयति। यदपि उपपाद्यते तत् सप्रमाणम् उपपादनीयं खलु। अतः एतादृशं चिन्तनम् अनुसन्धानं भगवता ऋषिणा एव पूर्वम् अनेन वामदेवेन अनुगृहीतम्। योऽयं वामदेवः सम्पूर्णं प्रपञ्चमेव ब्रह्मरूपेण अनुसन्धाने सर्वथा समर्थः आसीत्। अतएव अहम् अनुरभवं सूर्यश्च इत्याकारकं भगवदुपासनं स्वात्मन्यपि आत्मत्वेन रूपेण परमपुरुषस्य अनुसन्धानं कर्तुम् अनुष्ठानप्रकारं समुपदर्शयति। यस्य च अनुसन्धानस्य उपपादनं भगवता बादरायणेनापि ब्रह्मसूत्रे उपदर्शितम्। सः वामदेवः ऋषिः उपपादयति। गर्भेऽनुसन्नन्वेषामवेदमहं देवानां जयिमानि विश्वा शतं अथ श्येनो जवसा निरदीयमिति गर्भ एव एतच्छयानो वामदेव उवाच। वामदेवः एवम् उवाच। वामदेवः ऋषिः इत्थं प्रकारेण उवाच। कुत्र आसीत् एतत् उपपादनसन्दर्भे इति चेत् गर्भे एव शयानः। यतोहि गर्भावस्थायामेव अवस्थानम् एतस्य पुरुषस्य जन्म तत्रैव जन्म अभवत्। द्वितीयं तु बाह्यं जन्म, तृतीयं तु पुनः अन्ततो गत्वा तत्र अपरं कर्मानुगुणं प्राप्यमाणं जन्म। गर्भे यदा अनेन पित्रा मातरि समुपस्थापितः ततश्च पिता जातं तत्पुत्रं संस्कारेणापि संस्कृत्य अग्रे समुन्नयति। समुन्नीतः सः पुत्रः स्वीयं वयः पूर्णं गच्छति। ततश्च कृतकर्मानुगुणम् अन्यां योनिञ्च प्राप्नोति, पुनर्जन्म च अवाप्नोति। एतादृशं जन्मत्रयं समुपदर्शितं। प्रथमं द्वितीयं तृतीयं जन्म तदस्य प्रथमं जन्म
तदस्य द्वितीयं जन्म तदस्य तृतीयं जन्म इति। गर्भे स्त्रियां पित्रा सिक्तः अयं तर्हि सा भर्तारमेव आत्मभूयम् आत्मनि भावयति। भर्तारमेव आत्मानम् अत्र गतं भावयति। तत्रैव जनेः प्रारम्भः अभवत् इति कथं ज्ञायते इति चेत् तदर्थं ऋषेः सम्मतिम् उपपादयति वामदेवस्य। स च वामदेवः गर्भे एव शयानः तदेव दर्शयन्ति। एव एतच्छयानः गर्भे एव एतच्छयानः वामदेवः ऋषिः उवाच अकथयत्। यत् गर्भे शयानः एव अकथयत् इति चेत् तदानीमेव सः जातः, जीवप्रवेशो जातः। अतः सः जीवः तत्तादृशसामर्थ्यवान् अभवत्। तस्मादेव स्वकीयम् अभिप्रायम् उवाच। स्वेन साक्षात्कृतं विज्ञानं यत् वर्तते तत् प्रकाशमानयामास लोकोपकाराय उपदेशमकरोदित्यर्थः। एवमेव अन्यदपि दृष्टान्तादिकम् अस्माभिः पुराणादिभ्यः श्रुतं। गर्भे एव शयानः प्रह्लादः नारदमुखात् उपपादितं कथादिकं सर्वमपि अशृणोत्। अतः बहुत्र अस्मत्कृते एतादृशं प्रमाणादिकं समुपलभ्यते। अतः अभिमन्योः विषये तथापि सः पूर्णरूपेण उपदेशं धनुर्विद्याय सम्बन्धि विषयमेव पूर्णरूपेण उपदेशपरम्परायाम् अवाप्तवान् आसीत्। गर्भे एव शयानः। एते तु ज्ञानं प्राप्तवन्तः, परन्तु एषः वामदेवः ऋषिः प्राप्तं विज्ञानं लोकोपकाराय उपदेशमपि अकरोत् इति तु विशेषः। वामदेवः एवमुवाच। किमिति? गर्भेऽनुसन्नन्वेषामवेदमहं देवानां जनिमादिविश्वा। गर्भे सन् येषां देवानां दिव्यतीति देवः प्रकाशभूयिष्ठाः। एतेषां देवानां प्रकाशभूयिष्ठानाम् इन्द्रियादीनां वागादीनाम् इत्यर्थः। वागादि इन्द्रियाण्यपि देवशब्देन उच्यन्ते, यतोहि एते प्रकाशन्ते। एते स्वस्वकार्येण राजन्ते खलु, प्रकाशभूयिष्ठाः भवन्ति। वाग्विलासेन वागिन्द्रियं राजते, दर्शनेन दर्शनशक्त्या दृष्टिप्राप्त्या त्वगिन्द्रिय चक्षुरिन्द्रियं राजते, दीव्यति। आघ्राणकरणेन घ्राणेन्द्रियं राजते। एवं प्रत्येकमपि इन्द्रियं स्वस्वकार्यादिना दीप्यमानं भवति इति कृत्वा एतानि इन्द्रियाण्येव वागादीनि देवशब्देन उच्यन्ते। एतेषां देवानां जनिमानि जन्मानि एवञ्च विश्वानि सर्वाणि अपि। केवलं वागादि इत्येवम् उक्तम्, उपलक्षणविजया सर्वेषामेव। नाम लोके विद्यमानानां सर्वेषामपि पदार्थानां वस्तूनाम् इन्द्रियाणां निखिलानां च जनिमानि
अहम अवेद अन्ववेद अहम अहो अहो इति आश्चर्यम् अनुबुद्धवान् इत्यर्थः अहम तत्रैव भूत्वा ज्ञातवान् खलु प्रसिद्धमिदम् एतत्तु ज्ञातुं शक्यते ज्ञातवान् अहम् इति अहो आश्चर्यं सत्यं खलु गर्भे एव एतत् अवगत्य आयान्ति इति चेत् तदाश्चर्यमेव केचन दैवप्रसादेन लब्धाः भवन्ति तैः अध्ययनमेव न कृतं तथापि तत्तादृशं ज्ञानं तेषां कृते आगर्भादेव भवति जन्मानन्तरमेव तत्तादृशं ज्ञानादिकं येभिः पूर्वमेव प्राप्तम् इत्येवं रूपेण ज्ञायते अतः जन्मतः एव एते ज्ञानिनः यथा जन्मतः एव श्रीमान् भवति श्रीमन्तः भवन्ति श्रीमान् भवति है ना आजन्मादेव बार्न ने गोल्डन स्पून इत्यादि रूपेण वदन्ति खलु बार्न वित् गोल्डन स्पून इत्येवं जन्मतः एव श्रीमन्त्वं तेषां परम्परायामेव आयाति केषाञ्चित् तु जन्मतः एव एते ज्ञानिनः नाम किञ्चिदेव अभ्यासं कारयामः झटिति सर्वं ते अवगत्य अग्रे सरन्ति सकृत्पाठिनः भवन्ति कदाचित् सकृत्पाठोऽपि नापेक्षितः एकवारं पश्यन्ति चेत् एते अवगच्छन्ति अवगत्य तद्विषयकम् उपव्याख्यानादिकम् उपपादनादिकं टीका टिप्पण्यादिकं प्रवचनादिकं परामर्शादिकं स्वतन्त्रविचिन्तनादिकमपि उपपादयितुं समर्थाः भवन्ति तो एते रिच पर्सन बाय बर्थ तद्वत् विज्डम बाय बर्थ इत्येवं रूपेण वदामः अतः आजन्मतः एव एते ज्ञानिनः भवन्ति एवं सः वदति अहं देवानां विश्वस्य च सर्वस्य सम्पूर्णस्य च जनिमानि अहम् अन्ववेद खलु ज्ञातवानेव खलु आश्चर्यम् शतं मा पुरः आयसीः शतं बह्व्यः इत्यर्थः मां पुरः शरीराणि आयसीः अरक्षन् शताधिकानां शरीराणां रक्षणम् अहम् अकरवम् यतोहि पूर्वमेव सर्वं जानामि तर्हि रक्षणं कर्तुं शक्नोमि भवत्कृते अग्रिमा आपत्तिः का आयाति इत्येवं रूपेण ज्ञानं वर्तते चेत् तदापत्या भवन्तम् अहं रक्षितुं प्रभवामि पूर्वमेव ज्ञातवान् आसम् अतः सर्वेषामपि बहूनां रक्षणमकरवम् यथा लोहमयकवचं भवति चेत् रक्षितं भवति आघातादिना तथा अहं बहूनां परिरक्षणम् अकरवं यतः अहं गर्भे विद्यमानः एव विश्वस्य सम्पूर्णस्य उत्पत्तिं ज्ञातवान् आसम् अरक्षन् रक्षणमकुर्वन् शतं मा पुरा आयसीररक्षन् अथ श्येनो जवसः निरदीयमिति अधोदः पश्यन् श्येन इव जलं भित्त्वा जवसा निर्गते निरदीयं निर्गतः अहम् एतादृशं सम्पूर्णस्य विश्वस्य रहस्यम् अहं जानामि तदानीम् अहं यस्य कस्यापि अपाये यस्य कस्यापि आघाते
प्राप्तो न भवामि किं करोमि श्येनः इव जवसा निर्गतो भवामि यथा श्येनः यस्य कस्यापि ताडने प्राप्तो न भवति बुद्धिमान् भवान् इतः उत्थापयति चेत् ततः निर्गच्छति केचन बुद्धिमन्तः अत्यल्पकायाः भवान् ताडयितुं प्रवृत्तो भवति ताडनात् प्रागेव एते अस्माकं पादतलात् अधस्तात् निर्गच्छति वयं चिन्तयामः सः इतः गच्छेत् इति कृत्वा अस्माकं ताडनम् इतः आनाय अत्र कुर्मः परन्तु सः इतः निर्गतो भवति कथम् इति चेत् यथा श्येनः बुद्धिमान् स्वकीयं स्थानं यथाग्र व्याघ्रस्य हस्तेपि सः न आयाति सिंहः भवति चेदपि तदहस्तेपि नायाति अत्यन्तं वेगशाली एतदपेक्षयापि वेगेन धावितुं समर्थः सिंहः एवञ्च आक्रमणमपि कर्तुं समर्थः तदत्र आक्रमणं करोति चेत् तत् इतः निस्सरति अग्रे गच्छति चेत् एषोऽपि धावन् पुनः द्वितीयवारं ग्रहीतुं शक्नोति अग्रे न गच्छति पृष्ठतः निर्गच्छति तर्हि पुनः स्वकीय बृहत् शरीरेण पुनः परिवर्तनं कृत्वा प्रतिनिवृत्तो भूत्वा तत्र गच्छेत् तदाभ्यन्तरे तत्तु अन्यत्र कुत्रापि निर्गच्छति एवं रूपेण यथा श्येनः बुद्धिमान् कस्यापि आघाते ताडने प्राप्तो न भवति तथा अहम् अत्यन्तं वेगेन जवसा निरदीयं निर्गतवान् अयं संसारः अत्यन्तं भयङ्करः यत्र क्वापि गच्छामः दुःखमेव क्लेश एव सुखमिति मत्वा गच्छामः पतिताः भवामः तस्मात् निर्गत्य बहिरागच्छामः चेत् अन्यः गर्तविशेषः सिद्धः वर्तते तत्र पतिताः भवामः तन्मास्तु इति बहिरागच्छामः तदानीं तृतीयो गर्तः सिद्धः तृतीयं विवाहमपि कारयितुं सिद्धाः भवन्ति गृहे विद्यमानाः गर्ते पातयितुं वयमपि अज्ञानेन पतिताः भवामः सुखलवलेशेन एवमेव भवति खलु लोके अत्र 100 लभ्यते तत्र 1000 लभ्यते अन्यत्र 1,00,000 लभ्यते इति कृत्वा गर्तात् गर्तान्तरं गर्तात् गर्तान्तरमेव गच्छामः यत्र क्वापि गच्छामः चेत् पतनमेव क्लेश एव अधिकादधिकरूपेण भयङ्करः एव सः भवति सुखरूपेण लेपेन आच्छन्नः कश्चन दुःखविशेषः एव सर्वत्रापि केचन एव योग्याः दृष्टिमन्तः पुरुषः बुद्धिमन्तः शास्त्राधिकारिणः सदुपदेशेन ये परम् अभिवृद्धाः तत्तादृशाः एव एतादृश भयङ्कर मायामय लोकात् निर्गताः भवितुमर्हन्ति अतः ऋषिः वदति अहं यथा कथमपि एतस्मात् जवसा निरदीयमिति वेगेन श्येनवत् इतस्ततः कृत्वा बहिर्निर्गतवान् लोकेपि एवमेव भवन्ति खलु केचन बुद्धिमन्तः योग्याः ज्ञानिनः ते कथम् आगताः कथं गताः इत्येव न ज्ञायते तथा ते सुखेन एतत् संसारं तीर्त्वा निर्गच्छन्ति अतः एतत् स्पष्टयति अहं 100 पुरायः यत् शताधिकशरीरादिकं भवति खलु तनवः शरीराणि अरक्षन् रक्षणमकुर्वन् अतः अधोदो पश्यन् शताधिकशरीराणां मध्ये अधोदो पश्यन् अधस्तात् अस्माकं दृष्टिः एवं भवेत् इतः कथं निर्गमेयम् इतः कथं निर्गमेयम्
अतः अधोधो पश्यन्नेव कथमपि आत्मज्ञानकृतसामर्थ्येन परमपुरुषस्य आत्मतत्त्वज्ञानं यद्वर्तते वेदान्तज्ञानं तत्सामर्थ्येन प्राप्तवैराग्यः तद्विषयकचिन्तनमेव कुर्वन् कथमपि निर्गतः। ब्राह्मणाः यथा कथमपि निर्गन्तुं शक्नुवन्ति, यतोहि ब्रह्मज्ञानिनः आत्मज्ञानिनः तत्सामर्थ्यं स्पष्टरूपेण वर्तते चेदेव एतत् संसारचक्रं यथा कथमपि तीर्त्वा निर्गन्तुं शक्नुवन्ति, अन्यथा एतच्चक्रे एव पुनः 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 वर्तुले पतिताः भवन्ति। अतः तत्तादृशम् उपपादनं कर्तुमेव एतस्य सम्मतिं दर्शयति। सुबोधिन्याम् एवम् अविदुषः जन्मचक्रपरिभ्रमणम् अनर्थशताकुलं जन्म शत एते जन्मचक्रं तस्य परिभ्रमणं तद्परिभ्रमणे किं भवति चेत् अनर्थमेव भवति। अनर्थम् एकं वा द्वयं वा न, शताधिक अनर्थानि तदेव भवति। तत् अनर्थशताकुलम् एतत् तत् अशुभैकास्पदम् अमुक्तं वैराग्याय अशुभैकास्पदमिदं चक्रं तत् शुभं नास्ति, अशुभमेव वर्तते। वैराग्याय एतत् उक्तं भवति। वैराग्याय चेत् एतत् किमर्थं वक्तव्यं चक्रम् अत्र तु अशुभमेव वर्तते इति किमर्थं वक्तव्यम्? अनर्थशताकुलम् इदम् इति किमर्थं वक्तव्यम्? अनर्थशताकुलम् इत्येवं रूपेण ज्ञानं भवति चेत् किञ्चित् वैराग्यं समागतं भवति। यदि तत्र सुखमेव इति भवति, एवमेव खलु वयम् इदानीं पर्यन्तमपि जानीमः। अत एव इदानीमपि वयं विवाहाद्यर्थं सिद्धाः। झटिति कदा अध्ययनादिकं पूर्णं भवेत्, कदा अस्मत्कृते किमस्ति भार्या प्राप्ता भवेत्, कदा वा अस्मत्कृते तत्तादृश संस्कारादि परिपूर्तिः भवति इत्येवं रूपेण स्नातकपदवीमेव प्राप्तुं वयं सिद्धाः। स्नातकाः कदा भवामः इत्येवं रूपेण चिन्तयामः। यतोहि अस्मत्कृते केवलं सुखमेव दृश्यते, तदन्तर्विद्यमानं दुःखादिकं न दृष्टिगोचरमायाति। परन्तु सर्वमपि एकैकदुःखाकुलं न, प्रत्युत शताधिकदुःखैः आकुलं तत् शताधिकदुःखैः आकुलत्वपरिज्ञानं यदा भवति तदानीमेव वैराग्यम् इत्याकारकं जागरितं भवति। अन्यथा वैराग्यस्य जागृतिरेव न भवति। अतः स्पष्टयति अथ विद्यायां प्रवर्तनाय विदुषः विमुक्तिं ज्ञापयन्ति महर्षेः आत्मनिष्ठस्य वचनमनुवदति। विद्यायां प्रवृत्तिः भवेत् तस्य विदुषः आत्मज्ञानिनः। अतः विमुक्तिः ज्ञापनं भवेत् तत्कृते, नाम एतस्मात् संसारात् विशेषेण मुक्तिर्भवेत्। तज्ज्ञापनाय ऋषेः वचनमपि, तज्ज्ञापनाय एव पूर्वं सर्वं प्रथमं जन्म द्वितीयं जन्म तृतीयं जन्म इत्यादिकं तु प्रोक्तमेव, परन्तु इदानीम् उक्तस्य कृते एकं ऋषेः वचनमपि अनुवदति। तदनुसृत्य वचनं ऋषेः वचनमेव प्रमाणरूपेण उपपादयति इत्यर्थः। कस्य? वामदेव ऋषेः वचनं तदुक्तं ऋषिणा इत्यादिना। सः किं वदति?
अहं गर्भे एव सन् येषां देवानां जनिमानि येषां देवानां जनिमानि जनि जन्म इत्यादिकं कारणम् इत्यादिकं जन्म इत्येतत् तदेव खलु भवति कारणादिकं सम्पूर्णस्य अस्य विश्वस्य किं वा कारणं स्यात् इति तु अहं गर्भे एव सन् ज्ञातवान् यावत् पूर्वम् आत्मज्ञानं भवति तावत् पूर्वं विमुक्तिः भवति सत्यं खलु अतः अहं तु गर्भे एव लोकस्य कारणं किं स्यात् इत्येवं रूपेण ज्ञातवान् लोकस्य कारणम् इति लोके अहमपि एकः मम एवं रूपेण पाञ्चभौतिकशरीर अवस्थित्या शरीरेण सह अवस्थानस्य किं कारणम् इति अहं पूर्वमेव जानामि चेत् तदनुगुणत्वेन रूपेण शीघ्रं विमुक्तो भवितुमर्हामि अहं पूर्वमेव ज्ञातवान् गर्भे एव ज्ञातवान् ज्ञात्वा बहूनां कृते उपदेशमपि कृतवान् अतः स्पष्टप्रतिपत्तिः मत्कृते वर्तते स्पष्टप्रतिपत्तिः मत्कृते वर्तते अतः अहं वेगेन एतस्मात् संसारात् बहिर्निर्गतवान् कथम् अधोधो गत्वा निर्गतवान् यथा श्येनः आघाते प्राप्तो न भवति संसारस्य आघातः खलु अयं मायामयस्य अस्य लोकस्य आघातः कस्य आघातः कदा कथं भवति इति वक्तुमेव न शक्यते व्यसनादिना अन्यान्यकारणादिना पतिताः एव भवन्ति मोहः विषयादिना अतः पतिताः भवन्ति अतः कथमपि अहं तादृश आघातादिना प्राप्तः न अभवम् ताडितः न अभवम् अधोधो गत्वा बहिर्निर्गतवान् यत्किमपि सुखमोहादिकमाया चेत् तत् कथमपि वर्जयित्वा अग्रे गतवान् तत् कथमपि अग्रे वर्जयित्वा ततोपि अग्रे गतवान् मोहमयप्रपञ्चः खलु भिन्न भिन्न रूपेण अस्मत्कृते लोलुपतां जागरयति यथा तथा एव सुख दुःखादि साधनादिकं सर्वमपि उपस्थापयति आपके लिए अधिकार दे देंगे पैसा दे देंगे स्थान दे देंगे इतना अच्छा अच्छा घर पैसा वगैरह साथ एक लड़की भी दे देंगे है ना एवं रूपेण मोहमाया लोकहाय भिन्न भिन्न रीत्या समायाति तथापि वामदेवः वक्ति अहं कथमपि एतेषां सन्तारणात् अधोधो गत्वा श्येनवत् बहिर्निर्गतवान् निर्गमेयम् इत्येवं रूपेण दर्शयति यदि अतः अहं पूर्वमेव ज्ञातवान् अतः एतत् कर्तुं शक्नोमि यावत्पर्यन्तं ज्ञानं न भवति तावत्पर्यन्तं तु तस्मात् बहिरागन्तुं न शक्नोति मायामयमिदम् एतत् सर्वमपि क्षणिकं योग्यं नास्ति अनेन कोऽपि किमपि शाश्वतं सुखं न भवति इत्याकारकं परिज्ञानं यावत्पर्यन्तं न भवति तावत्पर्यन्तं तु मोहितः एव भवति तत्र अतः तत् अहं पूर्वमेव ज्ञातवान् गर्भे विद्यमानः एव ज्ञातवान् गर्भे येन केनापि उपदिष्टं स्यात् ज्ञातवान् ज्ञानं तु कियत् तिष्ठति यथा भवत्कृतेपि इदानीं वर्गे वयम् उपदिशामः जानन्ति कदाचित् परीक्षायामपि उपयोगाय भवति उत न ज्ञायते यतोहि स्मृतौ आयाति चेदेव खलु लिखन्ति परन्तु एषः गर्भे एव सन् विद्यमानः वामदेवः उपदेशमपि अकरोत् नाम उपदेशं कर्तुं योग्यत्वेन रूपेण ज्ञानं इति चेत् स्पष्टप्रतिपत्तिः एव खलु भवेत् सम्यक् वयं जानीमः चेदेव खलु उपदेशं कर्तुं शक्नुमः
उपदेशं कर्तुं योग्यं यथा भवेत् तथा अहम् अवगतवान् गर्भे एव। अतः श्येनवत् एतत् प्रपञ्च लोलुपरूपे प्रपञ्चे अहं पतितः नाभवम्। श्येनवत् बहिर्निर्गतवान् अहं तदेव दर्शयति अत्र। एतत् तानि अन्ववेदिषं यथावत् अन्ववेदिषम् अनुसृत्य एकैकमपि तत्त्वं यथा वर्तते तथैव तदनुसृत्य तत् कीदृशं एतत् कीदृशं विश्वे इति सर्वस्यापि विज्ञानं ज्ञातवान्। नाम परामर्शपुरस्सरं निखिलमपि अहं गर्भे एव विद्यमानः अवगत्य स्पष्ट उपदेशादिकमपि अकरवम्। एतद्वेदनतः प्राक् मां शतम् अभेद्यः। एतत् वेदनं तु इदानीं मत्कृते अभूत्। अहं गर्भे एव विद्यमानः ज्ञातवान्। गर्भे एव विद्यमानः अहं ज्ञातवान् इति चेत् तत्पूर्वं मत्कृते तु असङ्ख्यानि जन्मानि अभवन्। तज्जन्मादिकं सर्वं तीर्त्वा एव अहम् इदानीं ज्ञातवान्। तदेव वदामः खलु आबहूः बहूनां जन्मनां फलरूपेणैव वयं ब्राह्मणरूपेण शास्त्राधिकारिरूपेण उपदिष्टस्य सम्यक् अवगमनसामर्थ्यविशिष्टरूपेण अत्र आगताः भवामः। अन्यथा बहवः तु लोके वर्तन्ते, मानवरूपेणापि वर्तन्ते, ब्राह्मणरूपेणापि वर्तन्ते, अन्यत्र अन्यत्र अटन्तः एव भवन्ति। केचन तु व्यापारादिकमेव कुर्वन्तः बहिरेव तिष्ठन्ति, अटन्तः एव भवन्ति। तेषां कृते तत्तादृशज्ञानविवेकस्य प्रयोगार्थमपि स्थानमेव नाभवत्। तत्र किमपि कारणं भवेत्, सर्वं तु तदीय प्रारब्धजन्मानुगुणमेव खलु। अस्मत्कृते अस्मदीयं प्रारब्धं सम्यक् आसीत्, अतः अस्मत्कृते एतादृश ज्ञानपरिपाकप्राप्त्यर्थमपि कश्चन सदवकाशः समुपलब्धः। समेषामपेक्षयापि श्रेष्ठः अयं वामदेवः गर्भे एव ज्ञानं प्राप्तुं योग्यः अभवत्। तत्तादृशं योग्यं जन्म प्राप्तुं पूर्वं तु तेन बहूनि जन्मानि व्यतीतानि। सत्यं खलु। अतः तदेव वदन्ति यत् बह्व्यः आयस्यः लोहमय्यः अभेद्याः पुरः पुरवदनेकभोगोपकरणसम्पन्ना देहाः अरक्षन् निर्गमात् तत्सर्वमपि जन्मादिकम् अहं पूर्वमेव व्यतीतवान्। स्वस्मात् असमर्पणं यथा न घटेत तथा स्थापितवत्यः। स्वस्मात् अपसर्पणं यथा न स्यात्। मेरे से बाहर जाना ही नहीं होगा, वैसा जन्म बहुत चला गया। इस जन्म में मैं नहीं जानता हूं तो क्या होगा, मायामय प्रपंच में पतित हो जाऊंगा, है ना। मैं बहुत प्रयास किया हूं पहले भी बहुत जन्मों में, परंतु बाहर नहीं आ पाया। बोलते हैं ना, आप बोलते हैं तो वैराग्य जाग जाता है, परंतु बाद में फिर सुख प्रपंच में ही लगना ऐसा हो जाता है। ऐसा तो बहुत जन्म मेरा चला गया। सब जन्म में प्रयत्न किया परंतु बाहर नहीं आ पाया। परंतु इस जन्म में मैं कैसे भी बाहर आ गया। कथम? श्येनवत् आगतवान्। क्यों? गर्भे एव सर्वं ज्ञातवान्। अतः स्पष्टयति स्वस्मात् असमर्पणं यथा न घटेत तथा स्थापितवत्यः बह्व्यः लोहमय्यः अभेद्याः अभवन्।
पूर्व शरीराणि सर्वाण्यपि यथा लोहमय शरीरादिकं कथमपि भेदितमेव न भवति तथा जन्मादिकम् अभूत्। बोलते हैं ना कभी, इस जन्म से तो नहीं होगा भाई। क्यों? मेरा तो रस बहुत, इच्छा बहुत है, इतना होना है, उतना होना है, ये होना है, यह। तत्तु कर्मानुगुणम, वो तो कभी भी कैसे भी हम छोड़ नहीं पाएंगे। हमारे कर्म के अनुगुण जो भी है वो हो जाएगा। तथापि आश्रम धर्मानुगुणम तत्तत् कर्मादिकं सुखादिकं भोगादिकं निखिलमपि अनुभवन्नेव मुक्तिमार्गमपि प्राप्नुयादिति भवितुमर्हति चेत् किमर्थं न कुर्यात्? नियमस्य अतिक्रमणं न करोति चेदनं यथा योग्यरूपेण भूत्वा तत्तदाश्रमधर्मादिकं निखिलमपि परिपालयन् सर्वमपि आश्रमधर्मादिकं कर्म भगवदाराधनरूपमेव कुर्वन् तदनुसन्धानपुरस्सरमेव प्रारब्धमपि अनुभवन् निस्सरति चेदपि सः तर्तुं शक्तो भवति, संसारमिमं तर्तुं शक्तो भवति। परन्तु ज्ञानम् आगच्छेत् खलु, तत् अत्यन्तं कठिनं समायाति चेत् कैसे भी बुद्धिमान होके श्येनवत् बहिर्निर्गच्छति। अति वेगेन कथमपि उपायेन इत्यर्थः। कोऽयम् उपायः इति चेत् यदस्मत्कृते दायित्वानुगुणं वर्णानुगुणम् आश्रमानुगुणं च प्राप्तं तत्सर्वमपि भगवत्कैङ्कर्यरूपं भगवदाराधनरूपम् अनुतिष्ठन् भगवत्सेवारूपम् अनुतिष्ठन् तेन कर्मणा एव आराधनेन भगवतः अनुसन्धानं कुर्वन् तदनुसन्धानेनैव उपासनेनैव एषः एतत् संसारमण्डलं तर्तुं शक्नोति। भगवान् कर्मार तत्र उपायः अपेक्षितः। कथं तर्तुं शक्नोति चेत् उपायेन श्येनवत् यावद्वेगेन करोति तावद्वेगेन बहिरायाति। अद्य इदानीमेव अवगत्य इतः एव आरम्भं करोति तर्हि शीघ्रमेव बहिरायाति। विलम्बेन करोति तर्हि विलम्बेन बहिरायाति। अस्मिन् जन्मनि तादृशम् उपायं न करोत्येव तर्हि जन्मान्तरम् अवाप्य तदग्रे इत्येवं रूपेणैव भवति। परन्तु तत्तादृशः उपायविशेषः अनुसन्धानप्रकारः विद्याविशेषः तद्विना कथमपि एषः मृत्युं तीर्त्वा अमृतम् अवाप्तुं न शक्नोत्येव। अतः तद्दर्शयन्ति सदृष्टान्तम् उदाहरणपुरस्सरं दर्शयति। सः वदति वामदेवः जन्मानि च मम बहूनि अभवन् लोहमय शरीरादि विशिष्टं तत् अभेद्यं शरीरम् एवं रूपेण प्राप्य, परन्तु एतस्मिन् जन्मनि गर्भे एव ज्ञातवान्, नाम शीघ्रं ज्ञातवान् इत्यर्थः। यावत् शीघ्रं जानीमः तावत् शीघ्रं बहिरागच्छामः। अतः श्येनवत् बहिरागतवान्। कानिचन पापानि एवं भवन्ति दुष्टानि जन्मजन्मान्तरस्य कृतेपि कारणानि भवन्ति। तत्तादृशानामपि पापानां निवृत्तिपूर्वकम् अस्मिन्नेव जन्मनि भगवत्तत्त्वानुसन्धानपुरस्सरं भगवन्तम् अवाप्तुं शक्नोति। तदर्थम् एषः भगवति शरणागतः भवेत्।
गुरौ शरणागतः भवेत् निरन्तरम् अनुसन्धानसहितः भवेत् स्वकीयं दायित्वानुगुणम् आश्रमानुगुणं वर्णानुगुणं च यद्यत् कर्तव्यं वर्तते तत्सर्वमपि अनुतिष्ठन्नेव भगवदनुसन्धानपुरस्सरं तम् अधिगन्तुं शक्नोति इत्याकारकम् उपायादिकं स्पष्टरूपेण अवगच्छति चेत् श्येनवत् वेगेन अस्मिन्नेव जन्मनि तर्तुमर्हति इदं संसारचक्रम् अन्यथा तु न अतः दर्शयति तत्रापि स्वस्मात् अथ एव अधो योनिष्वेव यथा लेशतोऽपि निर्गमनप्रसङ्गो न स्यात् तथा इत्येतत् अधोऽधो गच्छन्नपि गच्छामि चेत् कथं भवति मदीय लोहमयशरीरमिदम् अभेद्यं नाम कथमपि मोहात् तर्तुं न शक्नोमि तदानीं किं भवति अधोऽधो योन्यादिकमेव प्राप्तव्यं भवति तत्सर्वमपि प्राप्य अन्ततो गत्वा एतस्मिन् जन्मनि गर्भे एव विद्यमानः ज्ञानं प्राप्य नाम शीघ्रमेव ज्ञानं प्राप्य तर्तुं सिद्धः भवं शक्तः भवं इति दर्शयति लेशतोऽपि निर्गमनप्रसङ्गः न स्यात् अधोऽधो गमनं भवति चेत् बहिरागन्तुं शक्नोति वा न शक्नोत्येव यदि आयसीः इति विभक्तिव्यत्ययश्छान्दसः यदि आयसी एतद्गर्भे श्येनो भूत्वा निर्गर्भ एव एतच्छयानः शतं मा पुरा आयसीः इत्यस्ति खलु इदानीं तु वेदनानन्तरं अञ्जसा वेदनजनितवीर्यातिशयेन शीघ्रं श्येन इव जालं विदीर्य निरदीयम् शतं मा पुरा आयसीः मदीय शताधिकजन्मानि अभवन् इत्यर्थः मत्कृते तु शताधिकजन्मानि अतीतानि इत्यर्थः अतीतानि इत्यर्थे आयसीः इत्येवं रूपेण प्रयोगः भवति तत्र शरीराणि आयसीः अभवन् इत्यर्थः तत्र विभक्तिव्यत्ययादिकम् एवं वर्तते खलु यत् छान्दसप्रयोगः अतः आयसीः इत्येवं रूपेण वदति यत् तत् एवं रूपेण शरीराणि अभवन् अथ इदानीं श्येनो भूत्वा निरदीयम् इदानीं तु अहं श्येनवत् बुद्धिमान् भूत्वा निश्शेषेण निर्गतवान् जरा भी इस संसार में मेरा संबंध हो ही न होना ही नहीं ऐसा बाहर आ गया श्येनवत् बुद्धिमान् भूत्वा इत्यर्थः गर्भ एव शयानः यद् कथं तत्कृते गर्भे एव शयानः अहं वामदेवः उवाच अयं वामदेवः उवाच नाम अनेनैव ज्ञायते सः तदानीमेव तत्परिज्ञानं प्राप्तवान् इत्यर्थः निरदीयं निर्गतवान् गर्भे एव शयानः वामदेवः महर्षिः उवाच एवमुवाच गर्भे एव विद्यमानः सः वामदेवः महर्षिः एवं रूपेण उक्तवान् अतः तत्तादृश ज्ञानेन ब्रह्मज्ञानेन परमपुरुषस्य परिज्ञानेनैव एतत् संसारचक्रं विद्याकारकं तर्तुं शक्यते नाम अध्यात्मविकासो यावता न भवति तावता मुक्तिर्नास्ति इत्यभिप्रायः तत्तादृशः अध्यात्मविकासः यावच्छीघ्रं भवति तावच्छीघ्रं संसारमण्डलात् मुक्तो भवितुमर्हति इत्यभिप्रायः तदुक्तमृषिणा गर्भेऽनुसन्नन्वेषामवेदमहं देवानां जनिमानि विश्वा शतं मा पुरायसी
एवं विद्वान् अस्मात् शरीरभेदादूर्ध्वमुत्क्रम्य अस्मिन् सर्गे फलश्रुति एतादृशं ज्ञानं यस्य भवति तत्कृते फलं किमिति चेत् मुक्तिरेव फलम् मोक्षरूपफलं सः शीघ्रं प्राप्नोति मोक्षं प्राप्नोति चेत् अन्यत् सर्वं कथं चेत् यदवाप्तव्यं तत्सर्वं प्राप्य एव गच्छति प्राप्नोति ये परं मोक्षफलम् इच्छन्ति तेषां कृते इदं सुलभं किं सुलभम् अन्यत् यत् अर्थकाम धर्मादिकं फलं वर्तते तत् अवाप्तमेव भवति यतोहि मोक्षः चतुर्थः पुरुषार्थः प्रारब्धकर्मानुगुणं मत्कृते यो धर्मः मत्कृते यः कामः मत्कृते यः अर्थः सः अवाप्तव्यः एव तद्विना बहिरागन्तुं न शक्नोमि परन्तु अहम् अधिकाधिकम् अर्थं कामयन् प्रवृत्तो भवामि तथापि यावन् मया प्रारब्धानुगुणं प्राप्तव्यं तावदेव अहं प्राप्नोमि अधिकं तु अहं महान्तं प्रयासं करोमि चेदपि न प्राप्तुं शक्नोमि लोके पश्यामः मत्पार्श्वे एव विद्यमानः सः कोटिशः धनं वर्जति मदपेक्षया तत्तादृशं ज्ञानं तस्य कृते नास्त्येव अहं प्रयत्नं करोमि चेदपि अहं लक्षशः एव अधिगन्तुं शक्नोमि कोटिशः तु कदापि न यतोहि मदीयप्रारब्धानुगुणं तावदेव वर्तते तदीयप्रारब्धानुगुणं तत्कृते तावद् वर्तते यदि अहं मोक्षरूपस्य चतुर्थस्य प्रमुखस्य मुख्यस्य पुरुषार्थं विचिन्त्य प्रवृत्तो भवामि तद्विषये एव मोक्षे एव एकाग्रो भूत्वा गच्छामि तदानीं तत्पूर्वतनं पुरुषार्थादिकं यत् मया अवाप्तव्यं तत् आयात्येव तद्विना तु मोक्षो नास्ति यतोहि प्रारब्धं मत्कृते वर्तते एतावत् अवाप्तव्यमिति अतः तत् अवाप्तमेव भवति अतः स्पष्टयति यः मोक्षस्य एतादृशं रहस्यं विज्ञाय उपासनं कुर्वन्तो भवन्ति तत्तादृशानां कृते मोक्षस्तु अस्त्येव शरीरभेदोऽपि भवत्येव ऊर्ध्वम् उत्क्रमिष्यन् स्वर्गे लोके सर्वान् कामान् आप्त्वा अग्रेसरो भूत्वा यद्यत् स्वर्गादिसुखादिकं च अन्यत् किमपि अवाप्तव्यं तत्सर्वमपि आप्त्वा प्राप्य एव अमृतो भवति अमृतः समभवत् अध्यायसमाप्तिद्योतकः इयं द्विरुक्तिः अथवा एतादृशं फलं तु प्राप्नोत्येव तत्ततो देशतोपि संशयो नास्ति इति वक्तुं वा द्विरुक्तिः इत्यपि वक्तुं शक्यते स्पष्टप्रतिपत्त्यक्तं द्विरुच्चारणं तदेव उपपादयन्ति तत्र सुबोधिनी एवं वामदेवस्य वचनमनूद्य श्रुतिः स्वयमाह स्वयं श्रुतिः वामदेवस्य वचनानुगुणत्वेन रूपेण वदति वामदेवस्य कृते एव एवम् अस्ति इति चेत् सः एव स्वयं ज्ञात्वा उक्तवान् अतः तदनुगुणत्वेन रूपेण एतादृशं एतस्य रहस्यं यः ज्ञात्वा अनुसन्धानरतो भवति सः वामदेवः एवं विद्वान् लोकपालादीनां सृष्टिं च आत्मानं विद्वान् लोकस्य लोकपालादीनां च सर्वेषां पूर्वोक्तक्रमेण सृष्टिं तत्प्रकारं च प्रथमं जन्म द्वितीयं जन्म इत्यादि रहस्यादिकं च ये विज्ञाय ज्ञात्वा
जानन् साक्षात् कुर्वन् साक्षात् कुर्वन् किं करोति साक्षात् कुर्वन् तस्य अनुसन्धानं करोति कस्य परमपुरुषस्य अनुसन्धानं करोति तदनुसन्धानं कुर्वन् किं भवति अस्मात् शरीरात् नाम भवतः अस्मिन् जन्मनि एव मोक्षं प्राप्नोति जन्मान्तरस्य निरीक्षणं कर्तव्यं नापतति कुतः अस्मिन्नेव जन्मनि जन्म जन्मान्तरादिष्वपि प्राप्तव्यं सुखादिकं प्रारब्धादिकं निखिलमपि अत्रैव प्राप्नोति अग्रिमं जन्म एव नास्ति अग्रिमजन्मादिकमपि निखिलमपि सङ्कोचं कृत्वा अस्मिन्नेव जन्मनि प्राप्नोति दुःखादिकम् अस्ति चेत् दुःखादिकं प्राप्नोति सुखादिक्यं वर्तते तत् सुखादिक्यमपि अत्र अस्मिन्नेव जन्मनि प्राप्नोति वयं लोके पश्यामः केषाञ्चित् कृते एकमपि पैसकं नासीत् उपविंशतिवर्षानन्तरम् अथवा 30 वर्षानन्तरं पश्यामः चेत् कोटिकोटिशः रूप्यकाणि तेषां सविधे भवति एवं श्रीमान् भवति नाम प्रारब्धं किमपि आसीत् तदिदानीमेव पूरणीयं तदानीं तद् आयाति तत्समीपे अतः तत्सर्वमपि धनादिकं जन्मजन्मान्तरे अवाप्तव्यमपि इदानीम् अवाप्य तत्सर्वं दानधर्मादिना धर्मकार्यादिना मन्दिरादिविनिर्माणेन दानादिना दरिद्रनारायणसेवादिना समाजसेवादिना अन्यान्यसेवादिना विनियुज्य यतोहि अर्थः गच्छेदेव खलु एतेषां परस्तात् प्रारब्धानुगुणं वर्तते तत्सर्वम् आयाति तत्सर्वं सर्वस्यापि विनियोगमपि कुर्वन्ति विनियुज्य तस्मात् विरताः भवन्ति ततश्च मुक्तौ अधिकारिणः भवन्ति अस्मिन्नेव जन्मनि अतः शरीरभेदात् ऊर्ध्वम् उत्क्रमिष्यन्तः एव सर्वं सुखभोगादिकं सर्वं सुखदुःखादिकं निखिलमपि प्रारब्धादिकम् अनुभूय किं भवन्ति मोक्षाधिकारिणः भवन्ति तत् स्पष्टयन्ति गच्छन् अमुष्मिन् स्वर्गे लोके अप्राकृते दुःख संभिन्ने लोकविशेषे सर्वान् कामान् इन्द्रादिलोकं वा भवेत् अन्यत् किमपि लोकं वा भवेत् देशान्तरं वा भवेत् अस्मिन्नेव लोके अथवा अन्यत् किमपि ग्रहान्तरं वा भवेत् चन्द्रादि मण्डलादिकं गत्वा वा चन्द्रलोकादिकं गत्वा वा मङ्गललोकादिकं गत्वा वा यत्र क्वापि गन्तव्यं तत्सर्वमपि गत्वा तत्र सर्वत्रापि अवाप्य क्रमात् तेन आत्मना सह प्राप्य अमृतः समभवत् अमृतः नाम मृतिरहितः मृतिरहितः इति चेत् मरणं नास्ति इति चेत् कोऽर्थः मरणमेव नास्ति इति चेत् पुनर्नायाति इत्यर्थः मुक्तः भवति इत्यर्थः न आयाति मुक्तः भवति तर्हि अपुनरावृत्तिलक्षणं मोक्षम् अपुनरावृत्तः अतएव जननमरणादिविहीनः जननमरणादिरहितः आनन्दमय आत्मामृत अनुभवैकनिष्ठः आनन्दमयस्य तस्य आत्मनः परमपुरुषस्य परमात्मनः दिव्यचेतनरूपेण विद्यमानस्य तस्य अनुभवैकरसः तदनुभवे एव विद्यमानः भूत्वा तत्रैव निष्ठः निश्शेषेण विद्यमानः भवति निश्शेषेण तिष्ठति इति निष्ठा किञ्चित् क्षणमपि तं विहाय बहिर्नायाति तथा तस्मिन् भवति निश्शेषेण निष्ठः सः मृतिरहितः अमृतः मोक्षाधिकारी मुक्तः समभवत् सः मुक्तो भवति भवत्येव तत्र लेशतोपि संशयो नास्ति स एवं विद्वान् अस्मात् शरीराय ऊर्ध्वमुत्क्रम्यास्मिन् सर्गे लोके सर्वान् कामानाप्त्वा मृतः समभवत् हरिः ओम् इति चतुर्थः खण्डः।